तर्हि भवान् कोयम्बत्तूर् इतः परम् आगमिष्यति, इदानीं न आगतवान् न अभवत् भविष्यति भवितव्यं हा अस्तु। इदानीं शिशोः वयः ओ अस्तु, इदानीं विद्यालययोजनस्य समयः अपि अस्ति किल, योजितवन्तः अस्तु अस्तु। कथम् अग्रजः कुशली वा? दिलीपः सः कोयम्बत्तूरे एव किल इदानीमपि? बहु सन्तोषः, बहुकालानन्तरं भवान् आहूतवान् इति। अहम् इदानीम् एकं विवाहार्थम् आगतवान् वडगर इति स्थानं प्रति, तत् समाप्य इतः परं गमनस्य सर्वं सज्जता चलति। इदानीं तु अहं कोच्चिन् मध्ये एव, यत्र महाविद्यालयः अस्ति तस्मिन् तस्य अन्तः एव मम वासः अस्ति, नास्ति।